गुरवे नमः। सर्वेभ्यो नमो नमः। अधुना अहम् अज्ञातकवेः सुन्दरम् आध्यात्मिकं मराठीकाव्यं संस्कृतानुवादितं कृत्वा प्रस्तौमि। कः रक्षति गर्भे तत्र कः पूरयति वातं, कः निर्माति शिशोः कृते जन्मनः पूर्वमेव अमृतवर्षं, कः वादयति श्वासेषु प्रभुस्मरणस्य मधुरतन्त्रीः, कः निर्माति अनाहतनादं येन प्रकाशितं मानसगर्भगृहम्। प्रकाशितार्थं मानसगर्भगृहं कः प्रज्वालयति आन्तरज्योतिं, प्रभुस्मरणार्थम् अहर्निशं कः ददाति निरन्तरं स्फूर्तिं। कणः इव बीजात् कः वर्धयति वटवृक्षं, कः ददाति फलमधुरतां पीत्वा मृत्तिका जीवनम्। कोकिलकण्ठाय कः ददाति गन्धर्वस्य अपूर्वदानं, प्राप्ते वसन्ते आम्रवृक्षे कः प्रफुल्लयति तस्य गीतम्। कः रञ्जयति मयूरपिच्छे कौशेयेन्द्रचापस्य मरणान्, वर्षति मेघे निबिडवने कः नृत्यति तेन सार्धम्। निद्रायामपि नयनयोः स्वप्नो भूत्वा कः जागरति, सुखदुःखयोः हृदये उषित्वा कः निरन्तरं सङ्गीकरोति। कः कथम् इत्याभ्यां प्रश्नाभ्याम् आयुषः सन्ध्या भवति, शरणं गते श्रीसद्गुरुं चेत् कर्तुपरिचयं भवति। कर्ता एकः रघुनन्दनः इतीदं शरणागते सति एव जानाति, मानसप्रश्नान् नष्ट्वा एकतत्त्वमिदं मनसि प्रकटयति। अस्मात् गुरुकृपाऋणात् मुक्तः भविष्यति कः कथं, मस्तकहस्तं सदैव वत्सलं यथा जनन्याः अस्ति स्थापितम्। धन्यवादाः।